कवये मुह्यन्त्यं सूरयः यो वारिमृदां यथा विनिमयो तत्सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तुतिपदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतभिः शुश्रूषभिः निगमकल्पतरोर्गलितं फलं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः सम्यक् श्लोकैकश्रवणपठनमात्रेण कलिकृताखिलमलापुनोदपुटुत्रे श्रीमद्भागवते महामुनिकृते श्रीमद्भागवते महापुराणे अद्य पाठः। हरये नमः। श्रीकृष्णाय नमः। वैकारिकान्मनो जज्ञे देवा वैकारिकादशा दिग्वातार्क प्रचेता प्रचेतो अश्विवह्नीन्द्र उपेन्द्र मित्रकाः एतत्सर्वमभूत् वर्षपूगसहस्रान्ते तदण्डम् उदकेशयम् कालकर्म स्वभावस्थो अजीवो अजीनते भूर्लोककल्पितः भूर्लोकस्य नापितः तदा स्वर्लोकवृथा महर्लोको महात्मनः ग्रीवायां जनलोकश्च तपोलोकस्य नेत्र्योः एतत् सर्वम् अभूत् भूर्लोककल्पितः पद्भ्यां भूर्लोकस्तनापितः स्वर्लोककल्पितो मूर्ध्नि इति वा लोककल्पना इति श्रीमद्भागवते द्वितीयस्कन्धे पञ्चमोऽध्यायः षष्ठोऽध्यायः। वाचो वह्नेर्मुखं क्षेत्रं छन्दसां सप्तधातवः हव्यकव्यामृतान्नानां जिह्वा सर्वरसस्य च सर्वासूनां च वायोश्च तन्नासे परमायने अश्विनोरोषधीनां च घ्राणो गन्धस्य चैव हि रूपाणां तेजसां चक्षुर्दिवः सूर्यस्य चाक्षिणी कर्णौ दिशां च तीर्थानां श्रोत्रमाकाशशब्दयोः तद्गात्रं वस्तुसाराणां सौभाग्यस्य च वादनं त्वगस्य स्पर्श वायोश्च सर्वमेधस्य चैव हि रोमाणि उद्भिजजातीनां यैर्वा यज्ञस्तु संवृतः केशश्मश्रु नखान्यस्य शिलालोहाभ्रविद्युताम्। एवं क्रमेण उत्पत्तिक्रमः अत्र अभिधीयते। आध्यात्मिक आदिदैविक आदिभौतिकादिरूपस्य जगतः यद्यपि इदं विश्वं यदस्माकं भासते इदं विश्वं कीदृशं रूपं वर्तते आध्यात्मिकरूपं वर्तते आदिदैविकं वर्तते आदिभौतिकमपि वर्तते। एवञ्च एतादृशरूपस्य प्रपञ्चस्य हरेः मुखादेव मुखादिरूपस्य उत्पत्तिः तस्य ततो भिन्नत्वम् अतः भगवतः अवयवेभ्यः एतेषां चराचरात्मकप्रपञ्चस्य यदा सृष्टिरुच्यते अस्माभिः तदानीं जगतश्च ब्रह्मणश्च स्वयं भेदः सिद्धः। अनयोर्मध्ये कार्यकारणभावो वर्तते एवञ्च भिन्नत्वं वर्तते। अपि च भगवानेव एतस्य जगतः सृष्टिकर्ता वर्तते इति दृष्ट्या जगदुत्तमत्वं भगवतः स्वयं सिद्धम्। यतः सृष्टिं कः करोति भगवान् करोति अतः तत्पदार्थेभ्यः भगवतः उत्तमत्वं स्वयं सिद्धम्। तदुत्तमत्वं प्रतिमावादस्य रूपत्वञ्च प्रतिपाद्यते अस्मिन् अध्याये। इदानीम् अत्र अस्मिन् अध्याये किं निरूप्यते इति चेत् प्रतिमावत् अस्य रूपत्वञ्च अस्य यद्रूपं वर्तते विराट् रूपं वर्तते तत् लोकानां प्रतिमारूपं भवति इति अत्र पुनः अस्मिन् अध्याये प्रतिपाद्यते। तत्र प्रथमम् अध्यात्म इन्द्रिय तदभिमानि देवतादि सर्वपदार्थानां तदङ्गेभ्यः उत्पत्तिप्रकारं
निरूपयति। इदानीं ज्ञातं वा? आध्यात्मिका जगत् इति वर्तते इति उक्तम् अस्माभिः। आध्यात्मिकत्वं नाम किम् इति चेत् अध्यात्म इत्यस्य इन्द्रिय तदभिमानि देवताः याः वर्तन्ते ते आध्यात्मिकाः इत्युच्यन्ते। एवञ्च तादृशदेवतादि सर्वपदार्थानाम् उत्पत्तिः कथं भवति? भगवदङ्गेभ्यः एव। भगवतः शरीरे यानि अङ्गानि विलसन्ति तेभ्यः अवयवेभ्यः अङ्गेभ्यः शरीराङ्गेभ्यः इन्द्रियाभिमानि देवतानाम् उत्पत्तिः इति इदानीम् आरम्भे उच्यते। तदुच्यते वाचो वह्नेर्मुखं क्षेत्रं छन्दसां सप्तधातवः इति अत्र उक्तम्। वाचः वह्नेर्मुखं क्षेत्रं छन्दसां सप्तधातवः हव्यकव्यामृतान्नानां जिह्वा सर्वरसस्य च इति ब्रह्मदेवः नारदम् उद्दिश्य वदति, अयि भो ब्रह्मर्षे नारद, चक्षुः सूर्यो अजायत, मुखादिन्दश्च अग्निश्च प्राणाद्वायुरजायत इति पुरुषसूक्ते भगवतः अङ्गेभ्यः एव सर्वेषां देवतानाम् उत्पत्तिः इति पुरुषसूक्ते यदुक्तं तदेव इदानीं भागवते अस्माभिरुच्यते इति ब्रह्मा वदति। अतः वदति वागीन्द्रियं वर्तते। वागीन्द्रियस्य अभिमानी देवः कः? अग्निः। एवञ्च अग्नेः अपि परमपुरुषस्य मुखादेव उत्पत्तिर्भवति। एवञ्च परमपुरुषस्य वदनात् कस्य उत्पत्तिः? अग्नेरुत्पत्तिः। अग्निः कस्य इन्द्रियस्य अभिमानी भवति? वागीन्द्रियस्य अभिमानी भवति। एवञ्च वागीन्द्रियस्य यः अभिमानी देवः वर्तते अग्निः, तस्य उत्पत्तिः कस्मात्? भगवतः वदनात्। एतदेव पुरुषसूक्ते उक्तं मुखादिन्द्रश्च अग्निश्च प्राणाद्वायुरजायत मुखाद् इन्द्रश्च अग्निश्च इति उक्तम्। अग्निः भगवतः मुखादेव समुत्पत्तिः इति पुरुषसूक्ते यदुक्तं तदेव भागवते अत्रापि उच्यते। एवञ्च वाचो, वाचः इत्यस्य अर्थः कः? वागिन्द्रियस्य वक्तव्यस्य च तदभिमानिनः वह्नेः अग्निदेवस्य वह्निः नाम अग्निदेवस्य च पुरुषस्य मुखं क्षेत्रं योनि तत्र उच्यते। मुखं क्षेत्रं, मुखं क्षेत्रम् इत्यस्य किं? मुखं क्षेत्रं, क्षेत्रं नाम योनिः, कारणम् इत्यर्थः। एवञ्च अर्थात् उत्पादकम्। एवञ्च भगवतः यन्मुखं वर्तते तन्मुखं वागीन्द्रियाभिमानि देवतायाः अग्नेः कारणं भवति। अर्थात् भगवतः मुखादेव अग्नेरुत्पत्तिः, स च अग्निः वागीन्द्रियस्य अभिमानी देवः इति उच्यते अत्र। अनन्तरं किमुच्यते? क्षेत्रम्। क्षेत्रम् इत्यस्य कः अर्थः इति चेत् अत्र कोशं शृणोतु इत्युक्त्वा कोशः एवं वर्तते। कोशः किं वर्तते? क्षेत्रं पुरे गृहे देहे केदारे योनि भार्ययोः एतेषु अर्थेषु तत्र क्षेत्रशब्दस्य प्रयोगः वर्तते। क्षेत्रं नाम क्षेत्रं स्थानम् इत्यर्थः वर्तते। पुरम् इत्यर्थः काशीक्षेत्रे इत्यस्य अर्थः कः? तत्र पुरम् इत्यर्थः नगरम् इत्यर्थः। तत्र क्षेत्रं नाम गृहस्यापि इदम् अस्माकं क्षेत्रं नाम गृहम् इत्यर्थः। देहस्यापि क्षेत्रम् इत्युच्यते। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तत्राहुः क्षेत्रज्ञ इति तद्बुधः अन्त इति श्रीकृष्णः स्वयं तत्र भगवद्गीतायाम् उक्तवान्। अतएव क्षेत्रं नाम देहः। अपि च केदारस्यापि क्षेत्रम् इति वर्तते। केदारो नाम क्षेत्रं यत्र बीजानाम् अवापः भवति, धान्यम् उपलभ्यते
तदपि क्षेत्रं भवति। अनन्तरं योनिः इत्यर्थः वर्तते क्षेत्रम् इत्यस्य। भार्यायाः अपि क्षेत्रमिति शब्दप्रयोगः वर्तते। अतः योनिस्त्रीणां भगे स्थाने कारणं ताम्रके पणे इत्यपि वर्तते। अतः योनिः नाम कारणम् इत्यर्थः अत्र यादवकोशे एवं वर्तते। अनन्तरं गायत्री उष्णिक् अनुष्टुप् बृहती पङ्क्ति त्रिष्टुप् जगति संज्ञानां सप्तानां छन्दसाम् अस्य पुरुषस्य त्वक् अर्थात् चर्म मांस रुधिर मेदो मज्जा अस्ति एताख्याः सप्तधातवः कारणं भवति इत्युच्यते। इदानीं ज्ञातं वा? सप्तानां छन्दसां सप्त छन्दांसि वर्तन्ते प्रधानतया। कानि तानि छन्दांसि इत्यस्य तत्र गायत्री उष्ण अनुष्टुप् च बृहती पङ्क्तिरेव च त्रिष्टुप् च जगती चैव इति सप्तछन्दांसि वर्तन्ते। छन्दसाम् अभिमानिनी देवताः याः सन्ति तासाम् उत्पत्तिः पुनः पुरुषस्य त्वक् चर्म मांस रुधिर मेदः मज्जा अस्ति इत्याख्याः सप्तधातवः ये सन्ति ते धातवः कारणम् इत्युच्यते। कारणानि इति वक्तव्यम् इति नास्ति, कारणम् इत्यपि वक्तुं शक्यते। ज्ञातं वा? अतः एवञ्च सप्तछन्दसां तदभिमानि देवतानां च क्रमशः त्वक्चर्म मांस रुधिरमेदो मज्जा अस्ति इति परमपुरुषस्य सप्तधातवः उत्पत्तिस्थानानि इति उच्यते। यद्यपि अत्र अयं प्रश्नः किं भगवतः अस्माकं यथा वर्तते तथा चर्म वर्तते वा, त्वक् वर्तते वा? चर्म मांसं रुधिरं मेदः मज्जा अस्ति इति यथा अस्माकं देहे सप्तधातवः सन्ति तदा किं भगवतः देहेपि सप्तधातवः वर्तन्ते वा? नैव वर्तन्ते। न खलु भगवतः प्रकृतो जातु देहः। भगवतः श्रीकृष्णस्य विष्णोः विराट् रूपस्य ब्रह्मणस्य कदापि प्राकृत अवयवाः न भवन्ति। यतः भगवतः चिन्मय शरीरत्वं वर्तते। अतः त्वक्चर्म मांसादि सप्त जडधातूनां कुतो वा तत्र अवकाशः इति चेत् न तस्य प्राकृता मूर्तिः मांसमेदोऽस्ति संभव इति। मांसमेद अस्ति संभवा प्राकृता मूर्तिः भगवतः कदापि नास्ति इति। एतद् हरेः यच्चिन्मयं शरीरं वर्तते तस्मिन् शरीरे एतादृश प्राकृतधातवः न भवन्ति, परन्तु अप्राकृतचिन्मय मांसादि धातवः वर्तन्ते इति अस्माभिः आकलनीयम्। भगवतः यद्रूपं वर्तते तत्पूर्णं रूपम् अप्राकृतं चिन्मयं ज्ञानानन्दमयं शरीरं। तत्र ये अवयवाः अस्माकम् उपलभ्यन्ते तेऽपि अवयवाः चिन्मात्र अवयवाः ज्ञानानन्दमयस्वरूपाः। एतद् अस्माकं मनसि आकलयितुं न शक्यते। कथं भवति? मेदः चिन्मयमेदः कथं भवति? किं वर्णैः वर्णयितुं शक्यते वा? पदैः वर्णयितुं शक्यते वा? न शक्यते। नास्माकं मनः तत्र प्रसरति। अतएव वेदः वदति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति। वाग्रूपेण पूर्णतः भगवतः स्वरूपं निरूपयितुं न शक्यते। भगवल्लक्षणं भगवतः गुणाः ये सन्ति तेषां गुणानां वर्णनं कथनमपि अस्माकं न शक्यते इति कृत्वा साकल्येन अवक्तृत्वम् अवाच्यत्वम्। अतएव
ಯಥೋ ವಾಚೋ ನಿವರ್ತಂತೆ ಇತಿ ಉಕ್ತಂ ಅಪ್ರಾಪ್ಯ ಮನಸಾ ಸಹ ಇತಿ ಉಕ್ತಂ ಅಸ್ಮಾಕಂ ಮನಃ ವರ್ತತೆ ಇದಾನಿಂ ಪ್ರಾಕೃತಂ ಮನಃ ವರ್ತತೆ ಅನೇನ ಪ್ರಾಕೃತ ಮನಸಾ ಅಸ್ಮಾಭಿಃ ಭಗವತಃ ಚಿನ್ಮಯಂ ಶರೀರಂ ಕಥಂ ಭವತಿ ಇತಿ ಪೂರ್ಣರೂಪೇಣ ಜ್ಞಾತುಂ ನೈವ ಶಕ್ಯತೆ ಅತಃ ಅಪ್ರಾಪ್ಯ ಮನಸಾ ಸಹ ಇತಿ ಉಕ್ತಂ ಅತಃ ಭಗವತಃ ಏತೆ ಅವಯವಾಃ ಸಂತಿ ಏತೆ ಧಾತವಃ ಸಂತಿ ಕಿಂತು ते सर्वेपि धातवः चिन्मयरूपाः धातवः हरये नमः अनन्तरम् एवञ्च सप्तधातुभ्यः त्वक् चर्म मांस रुधिर मेदो मज्जा अस्ति इति सप्तधातुभ्यः क्रमशः तदभिमानि देवताः समुत्पन्नाः सप्तधातवः उत्पत्तिस्थानम् इत्युच्यते केषां सप्तछन्दसाम् उत्पत्तिस्थानं भवति एवञ्च एतेभ्यः धातुभ्यः इदानीं केषाम् उत्पत्तिः इति चेत् द्वयोरुत्पत्तिः सप्त छन्दसाम् उत्पत्तिः इति एकम् अपरं किं छन्दोभिमानि देवतानाञ्च उत्पत्तिर्भवति देहसम्बद्ध छन्दोभिमानि देवताः सन्ति किल तेषामपि उत्पत्तिः भगवतः एतेभ्यः धातुभ्यः भवति अपि च अनन्तरं देव पितृ मनुष्य अन्न मुदुरादिरसाणां जिह्वायाः अभिमानी यः वर्णः वर्तते तस्य च परमपुरुषस्य जिह्वा एव उत्पत्तिस्थानं भवति तदेव उक्तं वाचो वह्नेर्मुखं क्षेत्रं छन्दसां सप्तधातवः हव्यकव्यामृतान्नानां जिह्वा सर्वरसस्य जिह्वा का क्षेत्रं भवति कारणं भवति तत्र अन्य पुनः हव्यस्य कव्यस्य अमृतस्य अन्नस्य अतः हव्यकव्य अमृतान्नानाम् अर्थात् हव्यं देवेभ्यः समर्प्यते कव्यं पितृभ्यः समर्प्यते अनन्तरं मनुष्याणां कृते अन्नम् एवञ्च मधुरादिरसाः सन्ति तेभ्यः सर्वेभ्यः जिह्वायाः यः अभिमानी वर्तते वर्णः तस्य च परमपुरुषस्य जिह्वा एव उत्पत्तिस्थानं भवति इति अत्र उच्यते तत्र उक्तं तत्र तदुत्पन्नत्वं तदाश्रितत्वं च तात्पर्यं न केवलम् उत्पन्नत्वं किन्तु तदेव तदाश्रितत्वं च अस्माभिः ज्ञातव्यं भवति हव्यादि सर्वान्नानां जिह्वेन्द्रियस्य च कषाय मधुरादि सर्वरसस्य च मधुर आम्ल लवण कटु कषाय तिक्तभेदात् इति षड्रसाः सन्ति षण्णां रसानाञ्च तस्य पुरुषस्य जिह्वा क्षेत्रम् इति अस्माभिः ज्ञातव्यम् इति उच्यते अनन्तरं सर्वासूनाञ्च वायोश्च तन्नासे परमाह्यने अश्विनोरोषधीनाञ्च घ्राणो गन्धस्य चैव हि इति उच्यते सर्वासूनाञ्च सर्व असूनाम् असुः असवः असुः नाम प्राणः अतः सर्वासूनाम् अर्थात् सर्वमरुतां मुख्यवायोश्च प्राणापान व्यान उदान समान इति पंचप्राणाः सन्ति किल तेषां प्रवाहवायोः मुख्यवायोश्च तन्नासे इत्यस्य तस्य हरेः नासापुटे क्षेत्रे परम आयने उत्तमाश्रयणे च
इति उच्यते। अर्थात् इदानीम् अभिमानिनोः अश्विनोः व्रीह्यादि ओषधीनाञ्च घ्राणेन्द्रियस्य च गन्धस्य च सुरभ्यसुरभ लक्षणस्य गन्धस्य च तस्य घ्राणः क्षेत्रम् उत्पत्तिस्थानम् इत्यर्थः। नपुंसकस्य घ्राणस्य पुंशक्तिमत्वद्योतनाय घ्राण इत्युक्तम्। घ्राणः इति अत्र प्रयोगः कृतः। घ्राणो गन्धः इति घ्राणम् इति नपुंसकशब्दः घ्राणम् इति वर्तते। अत्र घ्राणः इति प्रयोगः कृतः। घ्राणः इति कथम्? घ्राणम् इति भवेत् इति चेत् यद्यपि घ्राणशब्दस्य नपुंसकत्वं वर्तते तथापि नपुंसकस्य घ्राणशब्दस्य पुरुषशक्तिः यथा पुरुषेषु शक्तिर्यथा भवति तथा शक्तिमत्वद्योतनाय घ्राणः इति पुल्लिङ्गशब्दप्रयोगः अत्र कृतः इति ज्ञातव्यम्। क्लीबे यद्यपि घ्राणं गन्धवः घोणा नासा च नासिका इत्यमरः नपुंसकलिङ्गे घ्राणम् इति भवति। इन्द्रियस्य घ्राणं घ्राणेन्द्रियम् इत्युच्यते। गन्धवः घोणा नासा च नासिका इति अमरकोशे वर्तते। अतः घ्राणम् इति भवति। अत्र पुनः घ्राणः इति पुल्लिङ्गशब्दस्य प्रयोगः पुंस्त्वशक्तिमत्वम् इति तद्योतयितुं तथा कृतम् इति। एवञ्च सर्वासूनां मरुदां मुख्यप्राणस्य अस्माकं घ्राणेन्द्रियं कारणं तदेव सर्वासूनाञ्च वायोश्च तन्नासे परमायने इति वर्तते। नासे इति कुतः? नासे इति वर्तते। नासा नासे नासाः इति भवति। नासे इति द्विवचनम् अर्थात् नासापुटे नासापुटं नासापुटे नासापुटानि नासापुटं नासापुटे यतः पुटं द्वयं वर्तते। नासापुटम् एकं न द्वयं वर्तते अतः नासापुटे। क्षेत्रे परमायने अर्थात् उत्तम आश्रयणे च आश्रयत्वमपि वर्तते उत्पादकत्वमपि वर्तते इति ज्ञातव्यम्। एवञ्च परमपुरुषस्य यत् घ्राणेन्द्रियं वर्तते तद्घ्राणेन्द्रियं कस्य कारणं भवति इति चेत् घ्राणेन्द्रियस्य कारणं घ्राणेन्द्रियस्य अभिमानी देवते के अश्विनी देवते अश्विनी देवते घ्राणेन्द्रियस्य अभिमानी देवते। अपि च गन्धः औषधिसस्यानि यानि सन्ति तेषां सर्वेषां परमपुरुषस्य घ्राणेन्द्रियम् उत्पत्तिस्थानम् उत्पादकं भवति। अपि च तदेव तेषां सर्वेषाम् आश्रयस्थानमपि तदेव इति ज्ञातव्यं। न केवलम् उत्पत्तिस्थानम् आश्रयस्थानमपि तदेव तत्रैव वर्तन्ते। तत्रैव समुत्पन्नं तस्मादेव समुत्पन्नं तत्रैव तदेव आश्रयोऽपि भवति। अपि च पुनः रूपाणां तेजसां चक्षुर्दिवः सूर्यस्य चाक्षिणी कर्णौ दिशां च दीप्तानां श्रोत्रम् आकारदब्धयोः इति वर्तते। चक्षुरिन्द्रियः वर्तते। चक्षुरिन्द्रियस्य गुणः कः? न चक्षुरिन्द्रियः किं गृह्णाति? रूपं गृह्णाति। एवञ्च चक्षुरिन्द्रियविषयः रूपम्। अपि च तस्य रूपस्य प्रकाशनार्थं प्रकाशः आवश्यको भवति। यदि प्रकाशः न भवति रूपं न दृश्यते। यदि चक्षुरिन्द्रियं वर्तते परन्तु इदं पुस्तकं वर्तते इदं पुस्तकं यदि नीलं भवति अत्र नीलं रूपं वर्तते इति कथं ज्ञायते? यदि प्रकाशः न भवति। अतः चक्षुरिन्द्रियस्य तद्विषयीभूतस्य रूपस्य तत्प्रकाशकस्य तेजसस्य चक्षुरिन्द्रियः
स्थानम् अर्थात् कारणम् उत्पत्तिस्थानं भवति। अपि च द्युलोकः वर्तते। द्युलोकस्य चक्षुरिन्द्रियाभिमानी देवः कः भवति? सूर्यः। चक्षुरिन्द्रियस्य अभिमानी देवः कः? सूर्यः। एवञ्च सूर्यस्य परमपुरुषस्य चक्षुः यद्वर्तते तदेव उत्पत्तिस्थानम्। तदेव चक्षुः तत् उत्पत्तिस्थानं भवति। एतेषां समेषां चक्षुरिन्द्रियस्य द्युलोकस्य चक्षुरिन्द्रियाभिमानी सूर्यस्य रूपस्य च उत्पत्तिस्थानं किं? भगवतः चक्षुरिन्द्रियम् इति परमपुरुषस्य चक्षुः अर्थात् यत् अस्माकं दृश्यते तदेव उत्पत्तिस्थानं भवति। अपि च श्रोत्राभिमानी देवताः सन्ति। दिग्देवताः श्रोत्रेन्द्रियस्य अभिमानी देवताः भवन्ति। श्रोत्रेन्द्रियस्य अभिमानी देवताः काः? दिग्देवताः। एवञ्च दिग्देवतानां तथा शास्त्रं यद्वर्तते तस्य अपि च श्रोत्रम् इति यद् इन्द्रियं वर्तते, गोलकं वर्तते, तस्य उत्पत्तिस्थानं किम्? उत्पत्तिस्थानम् इति चेत् श्रोत्रेन्द्रियस्य शब्दस्य श्रोत्रेन्द्रियमेव भगवतः श्रोत्रेन्द्रियमेव उत्पत्तिस्थानं भवति इति उच्यते। रूपाणां तेजसां चक्षुः दिवः सूर्यस्य चाक्षिणी कर्णो दिशां च तीर्थानां श्रोत्रम् आकाशशब्दयोः इति उक्तम्। श्रोत्रं श्रोत्रेन्द्रियम् उत्पत्तिस्थानं कस्य कस्य इति उच्यते। एतत् सर्वम् उक्तं। श्रोत्राभिमानी देवताः सन्ति, देवताः वर्तन्ते। देवतानां तथा शास्त्रस्य अस्माकं श्रोत्रेन्द्रियस्य सर्वस्यापि उत्पत्तिस्थानं भवति भगवतः श्रोत्रम्। आकाशशब्दयोः इति वर्तते। आकाशे शब्दः वर्तते, अतः आकाशस्य सर्वस्यापि कारणं भवति भगवतः श्रोत्रम् इति उच्यते। अत्र कर्णौ दिशाञ्च तीर्थानां श्रोत्रम् आकाशशब्दयोः इति वर्तते। अत्र तीर्थानाम् इति वर्तते। तीर्थानां नाम किम्? तीर्थानां तीर्थाः इति भवन्ति। तीर्थाः नाम किं? गङ्गादितीर्थाः वा? नैव। तीर्थानाम् इत्यस्य तीर्थशब्दस्य शास्त्रम् इत्यर्थः। अतः भगवतः मध्वाचार्यस्य नामधेयं किम्? आनन्दतीर्थः। आनन्दतीर्थो नाम आनन्दकरं तीर्थं शास्त्रं यस्माद् भवति सः आनन्दतीर्थः। अतः तीर्थशब्दस्य शास्त्रम् इत्यर्थः। अतः अत्र कर्णौ दिशाञ्च तीर्थानाम् इत्यस्य शास्त्राणाम् इत्यर्थः, न गङ्गादितीर्थानाम् इति नार्थः। उत्तरत्र उच्यते गङ्गादितीर्थानि यानि सन्ति तानि तीर्थानि भगवतः नाडिभ्यः जातानि इति उत्तरत्र उच्यते। तदन्यदेव। अतः अत्र श्रवणसकाशात् तीर्थानाम् उत्पत्तिर्नाम शास्त्राणाम् उत्पत्तिः इत्यर्थः। तद्गात्रं वस्तुसाराणां सौभाग्यस्य दबादनम् एतदुच्यते। तीर्थशब्दस्य शास्त्रम् इत्यर्थः अस्माभिरुक्तं। कोशे किमुच्यते इति चेत् तीर्थशब्दस्य कुत्र प्रयोगः वर्तते? मन्त्रेऽपि तीर्थशब्दस्य प्रयोगः वर्तते। मन्त्रादि उपाध्याये
शास्त्रेषु अंबसि जले पावने जले तीर्थशब्दस्य प्रयोगः वर्तते। श्रोत्रेन्द्रियस्य तद्विषयस्य शब्दस्य आकाशस्य च हरेः श्रोत्रम् इन्द्रियं कारणं भवति। अनन्तरम् अनन्तरं तद्गात्रं वस्तुसाराणां सौभाग्यस्य दबादनं त्वगस्य स्पर्शवायोश्च सर्वमेधस्य चैव हि इति वर्तते। तद्गात्रं तस्य यद्गात्रं शरीरं वर्तते तदुच्यते इदानीं वस्तुसाराणाम् अर्थात् वस्तुश्रेष्ठानां श्रेष्ठवस्तूनां वस्तुबलानां वा सौभाग्यस्य तस्य हरेः गात्रं तस्य हरेः गात्रं नाम उत्पादकं भाजनं निदानम् अर्थात् आश्रयश्च भवति इत्यर्थः। वस्तुसाराणां वस्तुश्रेष्ठानां तद्गात्रं वस्तुसाराणां सौभाग्यस्य च भाजनम् इति उक्तं। तद्गात्रं नाम तत् भगवान् हरेः गात्रं शरीरम् उत्पादकं भवति इत्यर्थः। अर्थात् श्रेष्ठवस्तूनां तदनुभव योग्यता इति या वर्तते तस्याः योग्यतायाः अर्थात् सौभाग्यं वस्तुषु यत् सौभाग्यं वर्तते तस्य परमपुरुषस्य शरीरमेव उत्पत्तिस्थानम्। अपि च स्पर्शेन्द्रियं वर्तते। स्पर्शेन्द्रियं किं? त्वगिन्द्रियं। तस्य अभिमानी भवति वायुः। अपि च यज्ञः यज्ञस्यापि भगवतः त्वगिन्द्रियम् उत्पत्तिस्थानम् उत्पादकं भवति। तदुक्तं त्वगस्य स्पर्शवायोश्च सर्वमेधस्य चैव हि इति उक्तं। त्वगिन्द्रियस्य अर्थात् स्पर्शगुणस्य त्वगिन्द्रियेण किं गृह्यते? स्पर्शगुणः। अतः स्पर्शगुणस्य स्पर्शाभिमानी देवः कः? वायुः। तस्य सर्वमेधस्य मेधा नाम यज्ञः इत्यर्थः। सर्वमेधस्य सर्वरूपस्य यज्ञस्यापि अस्य हरेः त्वगिन्द्रियं क्षेत्रं भगवतः त्वगिन्द्रियमेव क्षेत्रं नाम कारणम् इत्यर्थः। हरये नमः। श्रीकृष्णार्पणमस्तु। हरये नमः।